श्रीमहागणाधिपते नमः अधः सरस्वतीकवचम् अस्य श्रीमहासरस्वतीकवचस्य प्रजापतिः ऋषिः बृहती छन्दः शारदा अधिदेवता सर्वतत्त्वविज्ञानसर्वार्थसाधनकवितासामर्थ्ये विनियोगः ॐ श्रीं ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः ॐ श्रीं वाग्देवतायै स्वाहा फालं मे सर्वदावतु ॐ ह्रीं सरस्वत्यै स्वाहेति श्रोत्रे पातु निरन्तरम् ॐ श्रीं ह्रीं भगवत्यै सरस्वत्यै स्वाहा नेत्रयुग्मं सदावतु ॐ ऐं ह्रीं वाग्वादिन्यै स्वाहा नासां मे सर्वदावतु ॐ ह्रीं विद्याधिष्ठातृदेव्ये वोष्टं सदावतु ॐ श्रीं ह्रीं ब्राह्म्ये स्वाहेति दन्तपङ्क्तिं सदावतु ॐ ऐं इत्येकाक्षरो मन्त्रो मम कण्ठं सदावतु ॐ श्रीं ह्रीं पातु मे ग्रीवां स्कन्धौ मे श्रीं सदावतु ॐ ह्रीं विद्याधिष्ठातृदेव्ये स्वाहा मे पातुनाभिकां ॐ ह्रीं क्लीं वाण्यै स्वाहेति मम हस्तौ सदावतु ॐ सर्ववर्णात्मिकायै पादयुग्मं सदावतु ॐ वागाधिष्ठातृदेव्यै स्वाहा सर्वाङ्गं सदाऽवतु ॐ सर्वकण्ठवासिन्यै स्वाहाप्राच्यां सदावतु ॐ सर्वजिह्वाग्रवासिन्यै स्वाहा अग्निदिशिरक्षतु ॐ ह्रीं श्रीं क्लीं सरस्वत्यै बुधजनन्यै स्वाहा सततं मन्त्रराजोयं दक्षिणे मां सदावतु ॐ ऐं ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैरुच्यां सर्वदावतु ॐ ऐं ह्रीं जिह्वाग्रवासिन्यै स्वाहा मां वारुणे अवतु ॐ सर्वाम्बिकायै स्वाहा वायव्ये मां सदावतु ॐ ऐं श्रीं क्लीं गद्यवासिन्यै स्वाहा माम् उत्तरे अवतु ओं ऐं सर्वशास्त्रवासिन्यै स्वाहा ईशान्यां सदा अवतु ॐ ह्रीं सर्वपूजितायै स्वाहा चोर्ध्वं सदावतु ॐ ह्रीं पुस्तकवासिन्यै स्वाहा अधो मां सदावतु ॐ ग्रन्थबीजस्वरूपायै स्वाहा मां सर्वतोऽवतु इति सरस्वती सरस्वतीकवचः